आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्य आयतनं वेद आयतनां भवति आपो वै पर्जन्यस्य आयतनां भवति एवं वेद यो वा नानाविधपरिमलपत्रपुष्पाञ्जलिं समर्पयामि धूपान्द्राक्षदान् समर्पयामि अनुग्रहपदाय नमः महादेव्यै नमः विष्णुपत्न्यै नमः ब्रह्मा विष्णुशिवात्मिकाय नमः भुवनेश्वर्यै नमः त्रिकालज्ञानसम्पन्नाय नमः श्रीमते लक्ष्मीनारायणपरब्रह्मणे नमः नानाविधपरिमलपत्रपुष्पाञ्जलिं समर्पयामि धूपान्द्राक्षदान् समर्पयामि अस्मिन् कुण्डे श्रीलक्ष्मीनारायणं ध्यायामि लक्ष्मीनारायणमावाहयामि लक्ष्मीनारायणब्रह्मणे नमः समर्पयामि ओम पाद्यां समर्पयामि अर्घ्यं समर्पयामि आदरणीयुक्तं ताम्बूलं परिगृह्यतां विश्वक्षेणाय नमः कदलीफलताम्बूलं निवेदयामि सर्वस्याप्ते सर्वमेव तेनाप्नोति सर्वं जयति ओम भूर्भुवः स्वः स्वाहा प्रजापतय इदं न मम